प्रधानमंत्री मोदी अद्य 150 नवनियुक्तार्थिभ्यः नियुक्तिपत्राणि वितरिष्यति। देशे 46 स्थानेषु आयोज्यन्ते वृत्यवसरमेलकानि। यूनः अपि प्रधानमंत्री संबोधयिष्यति। भारतमण्डपे आयोजिते G20 यूनिवर्सिटी कनेक्ट फिनाले इति कार्यक्रमं संबोधयिष्यति प्रधानमंत्री मोदी। सहस्रशः छात्राः, संकाय सदस्याः, कुलपतयः च भागग्रहणं करिष्यन्ति। मध्यप्रदेश विधानसभायां त्रयः केन्द्रीयमन्त्रिणः समेत्य 7 सांसदाः निर्वाचनरणे। नरेन्द्र सिंह तोमरः, प्रह्लाद पटेलः, फग्गन सिंह कुलस्ते, कैलाश विजयवर्गीय च भाजपादलपक्षतः निर्वाचनरणे स्पर्धन्ते। तमिलनाडुराज्याय कावेरी नद्याः जलापूर्तिं विरुध्य अद्य बेंगलुरुनगरे पिधानादेशः प्रवर्तते। नगरे अनुच्छेद 44+100 स्थापितमस्ति। विद्यालयाः, महाविद्यालयाः पिहिताः सन्ति। भाजपादलेन विपक्षदलानि पिधानादेशस्य समर्थने सन्ति। प्रधानमंत्री डॉक्टर एस जयशंकरः संयुक्तराष्ट्रस्य महासचिवेन एंटोनियो गुटेरेस इत्यनेन सह मिलितवान्। G20 सम्मेलनस्य सफलतां समेत्य महत्वपूर्णविषयेषु चर्चा। अद्य सायं संयुक्तराष्ट्रमहासभा संबोधयिष्यति विदेशमन्त्री। चीनदेशस्य हांगझू नगरे आयोजिते एशियाई क्रीडासु 2 स्वर्णपदके समेत्य 11 पदकैः सह 6ठे स्थाने भारतम्। अद्य तृतीय दिवसे अनेकपदकेभ्यः भारतीयक्रीडकाः स्वीयप्रदर्शनं विधास्यन्ति। अभिवादे, अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे। अथ वार्ताः विस्तरेण। प्रधानमंत्री नरेन्द्र मोदी अद्य दृश्य श्रव्य तंत्र सम्मेलनद्वारा 150,000 नवनियुक्तानाम् अभ्यर्थिनां नियुक्तपत्राणि वितरिष्यति। अस्मिन् अवसरे प्रधानमंत्री नियुक्तार्थि अभ्यर्थिनः अपि संबोधयिष्यति। देशे 46 स्थानेषु वृत्यवसरमेलकानि आयोज्यन्ते। केन्द्रप्रशासनस्य विभागैः सह राज्यप्रशासनस्य केन्द्रशासितप्रदेशेषु च नियुक्तयः भवन्ति। देशे नवनियुक्ताः अभ्यर्थिनः डाकविभागे, भारतीय लेखापरीक्षा लेखा विभागे, परमाणु ऊर्जा विभागे, राजस्व विभागे, उच्च शिक्षा विभागे, रक्षा मंत्रालये, स्वास्थ्य परिवार कल्याण मंत्रालये च कार्यं करिष्यन्ति। प्रधानमंत्री मोदी दिल्लीस्थ भारतमण्डपे विश्वविद्यालयानुदानायोगेन आयोजिते G20 यूनिवर्सिटी कनेक्ट फिनाले इति कार्यक्रमं संबोधयिष्यति। G20 जनसहभागिता आंदोलने देशस्य विभिन्न विद्यालयेभ्यः, उच्च शैक्षणिक संस्थानेभ्यः, कौशल विकास संस्थानेभ्यः 5 कोटितोप्यधिक युवभिः भागग्रहणं कृतमासीत्। G20 यूनिवर्सिटी कनेक्ट इत्यस्य आरम्भः भारतस्य यूना मध्ये भारतस्य G20 अध्यक्षतायाः अवगमनं, विभिन्नेषु G20 आयोजनेषु तेषां सहभागित्वं वर्धनोद्देश्येन कृतमासीत्। G20 यूनिवर्सिटी कनेक्ट इत्यन्तर्गतं देशे नैकाः कार्यक्रमाः आयोजिताः। G20 यूनिवर्सिटी कनेक्ट इत्यस्य अन्तिमचरणे कार्यक्रमस्थले प्रायः 3,000 छात्राः, संकाय सदस्याः, सहभागी विश्वविद्यालयानां कुलपतयः भागग्रहणं करिष्यन्ति। अशेषदेशात् छात्राः अस्मात् कार्यक्रमात् आभासीयमाध्यमेन संयुक्ताः भविष्यन्ति। केन्द्रीय मंत्रिमण्डलस्य नियुक्तिसमितिः प्रधानमन्त्रिणः परामर्शदस्य अमित खरे इत्येतस्य कार्यकालविस्ताराय स्वीकृतिं प्रदत्तवती। ध्येयं यत् अमित खरे गतशताब्द्याः 85 वर्षात्मकसमूहस्य सेवानिवृत्तः भारतीय प्राशासनिकः अधिकारी अस्ति। मध्यप्रदेशे विधानसभा निर्वाचनम् अवलम्ब्य भारतीय जनता पार्टी इति दलेन प्रत्याशिनां द्वितीया सूचिः प्रकाशिता। अत्र 39 आसनानां कृते प्रत्याशिनां घोषणा विहिता अस्ति। अवधेयास्पदमस्ति यत् भारतीय जनता पार्टी इति दलेन प्रत्याशिसूच्याम् एतस्यां 3 केन्द्रीयमन्त्रिभ्यः स्थानं प्रदत्तमस्ति। यत्र मुरैनास्थलस्य
दिमनीतः नरेन्द्रसिंह तोमरः नरसिंहपुरासनात् प्रह्लाद पटेलः अथ निवासस्थलात् फग्गनसिंह कुलस्तेः प्रत्याशित्वेन घोषितवन्तः सन्ति। अत्र क्रमे भारतीय जनता पार्टी इति दलेन विधानसभा निर्वाचनाय सांसदचतुष्टयमपि चितमस्ति। भाजपादलस्य महासचिवः कैलाशः विजयवर्गीयः इन्दौर विधानसभायाः क्रमाङ्कैकतः स्पर्धार्थं चितः अस्ति। एतत् निध्याय कैलाशः विजयवर्गीय समर्थकेषु महान् उत्साहः दृष्टिङ्गतः। पार्टी का आदेश है, खाली ये बताया था कि आपको कुछ काम दिया जाएगा, तुम ना नहीं करोगे, तुमको करना है। और एक नंबर का जब टिकट डिक्लेयर हुआ तो मुझे भी आश्चर्य हुआ, पर हम तो पार्टी के सिपाही हैं, पार्टी जो आदेश देगी वो करेंगे। 2/3 बहुमत की तरफ भारतीय जनता पार्टी बढ़ चुकी है, वो उससे आगे कितने सीटें बढ़ती है ये समय बताएगा। कावेरी नदी जलावंटनम् अवलंब्य कर्नाटक तमिलनाडु मध्ये गंभीरः विवादः प्रचलति। अत्र क्रमे राजनीतिः अपि जायमाना अस्ति। तावत् तमिलनाडु राज्याय कावेरी नद्याः जलापूर्तिं विरुध्य अद्य बेंगलुरुनगरे विधानादेशः प्रवर्तमानः अस्ति। बेंगलुरुनगरे 44% प्रवर्तितः अस्ति। विद्यालयाः महाविद्यालयाः अपि तत्र पिनद्धाः सन्ति। कर्नाटकस्य मुख्यमन्त्री सिद्धरमैय्यः उक्तवान् यत् तदीयं प्रशासनं प्रदर्शनकारिणः नैव नियन्त्रयिष्यति, परं शान्तिस्थिरतां सुनिश्चेतुम् अवधारयिष्यति। जनसंघस्य संस्थापकः अन्त्योदयस्य प्रणेता पंडित दीनदयालोपाध्यायस्य ह्यः जन्मजयन्त्यवसरे प्रधानमन्त्री नरेन्द्र मोदी दिल्लीस्थस्य भाजपा कार्यालयस्य सम्मुखे उद्याने पंडित दीनदयालोपाध्यायस्य 63 फीट मितोन्नतायाः प्रतिमायाः अनावरणं कृतवान्। दिल्ल्यां प्रधानमन्त्रिणा नरेन्द्र मोदिना सह भाजपादलस्य राष्ट्रीय अध्यक्षः JP नड्डा, केन्द्रीय रक्षामन्त्री राजनाथ सिंहः च पंडित दीनदयालोपाध्यायाय श्रद्धाञ्जलिं दत्तवन्तः। अस्मिन् अवसरे प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् अहं सर्वदा अस्मिन् विषये गर्वम् अनुभवामि यत् मम कृते यस्य दीनदयालवर्यस्य विचारैः वयं जीवामः, मत्कृते सः महान् व्यक्तित्वः अस्ति। तस्य चरणयोः उपवेशनं सौभाग्यमेव, स्वयमेव अयं महान् विषयः अस्ति। मेरे लिए वो बहुत महान व्यक्तित्व, उनके चरणों में बैठने का सौभाग्य मिलना, ये अपने आप में बहुत बड़ी बात है। लेकिन कभी कभी लगता है कि उनका जीवन भी रेल की पटरी से जुड़ा हुआ था। मेरा जीवन भी रेल की पटरी से जुड़ा हुआ रहा। सुबह उस पवित्र स्थान पर से मैं आज यहां सीधा एयरपोर्ट से आपके बीच आया हूं और ये शाम मुझे दिल्ली में पंडित दीनदयाल उपाध्याय पार्क में उनकी प्रतिमा के लोकार्पण का अवसर मिला है। और कितना अद्भुत सुखद संयोग हम देख रहे हैं। एक और ये दीनदयाल उपाध्याय पार्क है और सामने ही भारतीय जनता पार्टी का कार्यालय है। उनके ही रोपे गए बीज से आज बीजेपी का विशाल वटवृक्ष बन चुकी है। आवास नगर प्रकरण पेट्रोलियम प्राकृतिक वातीन्धन मंत्री हरदीप सिंह पुरी नवदिल्ल्यां अर्बन शिफ्ट फोरम एशिया इत्येतस्य मञ्चस्य सत्रम् उद्घाटितवान्। सः उक्तवान् यत् नगरीकरणस्य अस्मदीया यात्रा एका सफलता कथा अस्ति, या हि खलु अन्यदेशेभ्यः मानकत्वेन अस्ति। The projects that Urban Shift has taken up in India have laid special emphasis on restoring our water bodies, building resilience of our coastal zones, and I think these are critical actions for reducing GHG emissions, preventing land degradation and preserving biodiversity. Recent events in cities such as incessant rainfall, flooding and heat waves have made discussions on the conflict between construction-led urban planning and climate resilience even more urgent. विदेश मंत्री डॉक्टर एस जयशंकरः संयुक्त राष्ट्र मुख्यालये संयुक्त राष्ट्रस्य महासचिवम् एंटोनियो गुटेरेस इत्यमुं मिलितवान्।
उभयोः मध्ये वैश्विकसङ्घटने सततविकासलक्ष्यं सुदृढं कर्तुम् अथ तदीयपक्षतः भारतस्य G20 समूहस्य अध्यक्षतायाः योगदानम् अधिकृत्य चर्चा समाचरिता। अत्रान्तरे विदेशमन्त्री डॉक्टर एस जयशङ्करः अन्ताराष्ट्रियवित्तीयसंस्थानेषु परिष्काराय संयुक्तराष्ट्रप्रमुखस्य सुदृढप्रतिबद्धतायाः अनुशंसामपि कृतवान्। चीनदेशस्य हाङ्गझू स्थले अनुवर्तमानायाः नवदशैषीया क्रीडायाः द्वितीयदिने भारतेन लक्ष्यवेधक्रीडायां स्वर्णपदकं विजितम्। पुरुषाणां 10 मीटर एयर राइफल इत्येतस्यां समूहस्पर्धायां भारतेन स्वर्णपदकमेतत् जितम्। तत्रैव 10 मीटर एयर राइफल इत्येतस्यां व्यक्तिगतस्पर्धायाम् ऐश्वर्यप्रतापसिंहः कांस्यपदकं प्राप्तवान्। अपरत्र रोइंग पुरुष 4 इत्येतस्यां स्पर्धायां भारतेन कांस्यपदकजये सफलता प्राप्ता। भारतपक्षतः जसविन्द्र भीम पुनीत आशीष द्वारा अद्भुतं प्रदर्शनम् अवलोकितं गतम्। अत्र क्रमे श्रीलङ्कादलेन सह क्रीडिते महिला क्रिकेट द्वन्द्वे भारतेन स्वर्णपदकं जितम्। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।